अविवेकी गर्दभः। कश्चन गुरुः अनुग्रहोद्देशेन सह तदा तदा भक्तानां गृहं गच्छति स्म। स तु वृद्धः आसीत्, अतः दूरसञ्चारेण श्रान्तः भवति स्म सः। तथापि सः किमपि न वदति स्म, औदासीन्यं न प्रदर्शयति स्म वा। एकदा कश्चन शिष्यः एकं सुन्दरं गर्दभम् आनीय गुरवे समर्प्य अवदत्, श्रीमन्, भवतः सञ्चारार्थम् एषः गर्दभः समर्प्यते मया। एषः साधुः परिश्रमशीलः च, एतस्य पोषणम् अपि न क्लेशाय इति। गुरुः यद्यपि पादाभ्यां गमने क्लेशं न पश्यति स्म, तथापि शिष्यस्य सन्तोषाय गर्दभं स्वीकृतवान्। अनन्तरदिने तेन भूस्वामिनः गृहं प्रति गन्तव्यम् आसीत्। सः गर्दभस्य उपरि उपविश्य प्रयाणम् आरब्धवान्। शिष्यगणः तस्य अनुसरणम् अकरोत्। भूस्वामिगृहजनाः द्वारसमीपे एव गुरोः स्वागतं कृतवन्तः। तदुपरि पुष्पाणि विकीर्णवन्तः च। कानिचन पुष्पाणि गर्दभस्य उपरि अपि पतितानि। एतेन गर्दभस्य महान् सन्तोषः जातः। गुरुः गृहस्य अन्तः गतः। भूस्वामिनः सेवकाः गर्दभाय उत्तमम् आहारं दत्तवन्तः। ततः विश्रान्त्यर्थं तं गर्दभशालायां प्रशस्ते स्थले बद्धवन्तः च। भवान् महान् संवृत्तः, अस्मज्जातीयः कश्चित् एवं विशिष्टगौरवपात्रं जातः इति तु अस्माकं सर्वेषां सन्तोषाय इति भूस्वामिगर्दभाः तं प्रशंसितवन्तः। गुरोः गर्दभः मन्दहासं प्रकटितवान्। स्वस्य महत्त्वस्य वृद्धिः तेनापि अनुभूयते स्म। द्वित्रघण्टानन्तरं गुरुः गर्दभम् आरुह्य आश्रमं प्रति गतवान्। यदा गुरुः गर्दभम् आरुह्य भक्तानां गृहं गच्छति स्म, तदा गर्दभस्य उपरि उपविष्टाय एव तस्मै नमस्कारं समर्पयन्ति स्म भक्ताः। एतस्मात् गर्दभः विचिन्तयति स्म, सर्वे माम् अपि नमस्कुर्वन्ति इति। एकदा कस्यचित् धार्मिककार्यक्रमस्य निमित्तं गुरुः 3 दिनानि भूस्वामिनः गृहे एव वासं कृतवान्। तेषु दिनेषु गर्दभस्यापि सम्मानः। अतः भूस्वामिगृहं विशेषप्रियं जातं तस्य गर्दभस्य। कदाचित् सप्ताहं यावत् गुरुः आश्रमतः बहिः नागतः। अष्टमे दिने सः एकस्य भक्तस्य गृहं प्रति प्रस्थितवान्। प्रयाणलक्षणं ज्ञात्वा गर्दभः नितरां सन्तुष्टः। सर्वेषां प्रयाणम् आरब्धम्। मध्ये मार्गम् एकः चतुष्पथः प्राप्तः। ततः एकः मार्गः भूस्वामिनः गृहं प्रति गच्छति स्म। अपरः गुरुणा गन्तुम् इष्टं भक्तस्य गृहं प्रति गच्छति स्म। गर्दभः भूस्वामिनः गृहस्य मार्गम् अनुसर्तुम् ऐच्छेत्। कश्चन शिष्यः तम् अन्यमार्गं नेतुं प्रयत्नं कृतवान्। गर्दभः तेन मार्गेण गमनं निराकरोत्। शिष्याः बलात् तम् अपेक्षितमार्गेण नेतुं प्रयत्नम् अकुर्वन्। एतस्मात् गर्दभस्य महान् कोपः आगतः। सः क्रोधेन शरीरं कम्पयित्वा गुरुं पातयित्वा भूस्वामिनः गृहं प्रति अधावत्। भूस्वामिनः गृहम् अनतिदूरे एव आसीत्। गर्दभः महत्या आशया भूस्वामिगृहं प्राप्नोत्। यदा सः
अङ्गणस्य अन्तः गन्तुम् उद्युक्तः तदा भूस्वामिनः कश्चन सेवकः आगत्य दण्डेन तं प्रहृत्य ततः अधावयत्। वेदनाम् अनुभवन् गर्दभः ततः किञ्चित् दूरं गत्वा स्वगतम् अवदत्, प्रायः भूस्वामिनः सेवकः मां न अभिज्ञातवान् इति। कथा समाप्ता।